भूखण्डं वारणाण्डं परवरविरटं डम्पडं पोरुडम्पं डिं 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 डिडिम्बं दहमपि दहमै झम्पझम्पैश्च झम्पैः तुल्यास्तुल्यास्तु तुल्याः धूमधूमधूमकैः कुङ्कुमाङ्कैः कुमाङ्कैः एतत्ते पूर्णयुक्तम् अहरः करः पातु मां नारसिंहः। भूभृद्भूभृद्भुजङ्गं प्रलयरववरं प्रज्वलज्वालमालं खर्जर्जं खर्जदुर्जं कखचखचखचित् खर्जदुर्जर्जयन्तं भूभागं भोगभागं गगगगगगनं गर्दमत्युग्रगण्डं स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां नारसिंहः। येनाभ्रं गर्जमानं लघु लघुमकरो बालचन्द्रार्कदंष्ट्रो हेमाम्भोजं सरोजं जट जट जटिलो जड्यमानस्तु भीतिः दन्तानां बाधमानां खगट खगटवो भोजयानुः सुरेन्द्रो निष्प्रत्यूहं सराज गह गह गहतः पातु मां नारसिंहः। शङ्खं चक्रं च चापं परशुमशमिषुं शूलपाशाङ्कुशास्त्रं बिभ्रन्तं वज्रखेटं हलमुसलगदाकुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषम् वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः। पादद्वन्द्वं धरित्री कटिविपुलतरो मेरुमध्यूढ्वमूरुं नाभिर्ब्रह्माण्डसिन्धुः हृदयमपि भवो भूतविद्वत्समेतः दुश्चक्राङ्कं स्वबाहुं कुलिशनखमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्निः सुविद्युत्सुरगणविजयः पातु मां नारसिंहः।
नासाग्रं पीनगण्डं परबलमथनं बद्धकेयूरहारं रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रं गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशार्धार्धबाहुं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः। केके नृसिंहाष्टके नरवरसदृशं देवभीत्वं गृहीत्वा देवन्द्यो विप्रदन्दं प्रतिवचनपयायाम्यनप्रत्यनैषीः शापं चापं च खड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्येदैत्यनादं प्रकच विविदुषा पातु मां नारसिंहः। झं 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 झकारं झष झष झषितं जानुदेशं झकारं हुं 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 हकारं हरितकहसायं दिशेवं वकारं वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षं लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः। भूतप्रेतपिशाचयक्षगणशः देशान्तदुच्चाटना महज्वरं भयकरं शत्रुक्षयं निश्चयम् सन्ध्याकालजपन्तमष्टकमिदं सद्भक्तिभूवादिभिः प्रह्लादेव